ഓം നമോ ഭഗവദേ വസുദേവ ശ്രീമെന്നാരായണീയം ദശകം പത്തൊമ്പത് പ്രജേദസുഗളുടെ കഥ പ്രദോസ്തുനപ്തൃദുധർമ്മട പ്രാചീന ബർഹീരുവതൗ ശതധ്രുതൗ പ്രജേദസോ നമു സുചേതസുദാൻ അജീജന ത്വത് കരുണാഗുരാ പൂ ശുശ്രൂഷാസനരശാ പി पयोनिधिं पश्चिममेत्य तत्तडे सरोवरं सन्तभृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतो भवो भवल् सेवकदर्शनावृदः प्रकाशमासाद्य पुरः प्रजेदसाम् भक्ततमस्तवस्तवं स्तवं जबन्दस्तवमीजलान्तरे भवन्दमासे विषदायुधं समाह भवल् बभूवकालो ध्रुवन्न शीघ्रता तपोभिरेषामधिमात्रवर्दिभिः स यत् न हिंसा निरदो विपाविदः पितापि तेषां गृहयाधनारद प्रदर्शिदात्मा भवदात्मदां ययौ कृपाबलेनैव पुरप्रजेदसां प्रकाशमाघापदकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्जिदद्युदिः प्रजेदशां तावदयाचतामपि त्वमेव कारुण्यपराधरानदाः भवद्विचिन्ताभिशिवाय देहिनां भवत्त्वसौरुद्रनुदिश्च कामदा अवाप्यकान्तां तनयां महीरुहां तयारमध्वं दशलक्षवल्सरीं सुदोस्तु दक्षो ननु दक्षणाच मां प्रयास्य देदि न्यगदो मुदैवतान् तदश्च दे, दे कृदा दहन्तो द्रुहिणेन वारिदाः द्रुमैश्च दत्ताम् तनयामवाप्यताम् त्वदुक्तकालम् सुगिनो बिरे मिरे अवाप्यदक्षं च सुदम् कृदाध्वराः प्रजेदसो नारदलब्दयादिया अवा पुरानन्दपदम् तदाविदः ತ್ಮೀಶ ಪದಯ ನಾಥ ಪಾಹಿ ಮಾ ಹರ ಹರ ಪದೇ ನಮ ಹರ ಹರ ಮಹಾ ಸರ್ವತ್ರ ಗೋವಿಂದ ನಾಮ ಸಂಕೀರ್ತನ ಗೋವಿಂದ ಗೋವಿಂದ